यस्टरडे नमः संस्कृताय मित्रों, आपका आपके अपने चैनल यस्टरडे जुनून पर स्वागत है। टीजीटी और पीजीटी के अंतर्गत रखे गए महाकवि कालिदास जी द्वारा विरचित खंड काव्य मेघदूतम को मैं यहाँ पर प्रस्तुत कर रहा हूँ और उम्मीद करता हूँ कि आप इसको भी पिछले महाकाव्यों की तरह ही प्यार और सम्मान देंगे। महाकवि कालिदास विरचितम मेघदूतम पूर्व मेघ वाचनम। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः सापेन संगमित महिमा वर्षभोगेण भर्तुः यच्छश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन् द्रौकतिचिद्बला विप्रयुक्तः शकामि नीत्वा मासाङ्कनकवलया भ्रंसरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टशानुं वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधान हेतो अन्तर्बाष्पचिरमनुचरो राजराजस्य दध्यो मेघालोके भवति सुखिनो प्यन्यथा वृत्ति चेतः कंठाश्लेष प्रणयिनी जने किं पुनर्दूरसंस्थे प्रत्याशन्नेन भषिदयिता जीवितालम्बनार्थी जीमुतेन स्वकुशलमयी हारयिष्यन् प्रवृत्तिं सप्रत्यग्रैकुटजकुसुमै कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुखवचनं स्वागतं व्याजहार धूमज्योतिः सलिलमरुतां सन्निपातक्व मेघः सन्देशार्थाक्व पटुकर्णैः प्राणिभिः प्रापणीया इत्योशोक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतनचेतनेषु जातं वंशे भुवनविदिते पुष्करावर्तकानां जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः तेनार्थित्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽसि
भवतोऽहं याच्यामोघा वरमधिगुणे नाथ मे लब्धकामा संतप्तानां त्वमसि शरणं तत्पयोदप्रियाया संदेशं मे हरधनपति क्रोधविश्लेषितस्य गन्तव्या ते वशतिरलका नाम यच्छेश्वराणां वायोद्यानस्थितहरशिरश्चन्द्रिकाधौतुहर्म्याम् त्वामारूढं पवनपदवीम् उद्गृहीतालकान्ता प्रचिष्यन्ते पथिकवनिता प्रत्ययादाश्वसत्यः कषन्नद्धे विरहविधुरा त्वय्युपेक्षेत जायां न स्यादन्योऽप्यहमिव जनो यः पराधीनवृत्तिः तां चावश्यं दिवसगणना तत्परामेकपत्नी अव्यापन्नं अविहतगतिर्द्रक्ष्यसि भ्रातृजायाम् आशाबन्धः कुसुमसदृशं प्रायशो गणानां सद्यपाति प्रणयहृदयं विप्रयोगे रुणधिः मन्दं मन्दं नुदति पवनश्चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चातकस्ते सगन्धः गर्भाधानक्षणपरिचय अन्नमाबद्धमाला सेविष्यन्ते नयनशुभगं खे भवन्तं बलाका कर्तुं यच्च प्रभवति महिम् उच्छिलोन्ध्रामवन्द्यां तच्छ्रुत्वा ते श्रवणशुभगं गर्जितं मानुषोत्का आकैलाशान् विषकिशलय छेदपाथेयवन्तः सम्पत्स्यन्ते नभसि भवतो राजहंसा सहाया अपृच्छस्व प्रियसखमम् उत्तुङ्गमालिङ्ग्यशैलं वन्दे पुंसां रघुपतिपदैरङ्कितं मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहम्यक्तिश्चिरविरहज मुञ्चतो बाष्पमुष्णम् मार्गं तावत् शृणुकथयस्तत्प्रयाणानुरूपं
संदेशं मे तदनुजलद श्रोष्यसि श्रोत्रपेयम् खिन्नः खिन्नः शिखरिषु पदं निश्यगन्तासि यत्र क्षीणक्षीणः परिलघुपयः स्रोतोषां चोपभुज्य अद्रशृङ्गं हरति पवनः किंस्विदित्युन्मुखीभिः दृष्टोत्साहाश्चकितचकितं मुग्धशीदाङ्गनाभिः अस्थानादस्मात् सरसनिचूलात् उत्पतोन्मुखम् दिग्नागानां पथि परिहरन् स्थूलहस्तावलेपां रत्नच्छाया व्यतिकर इव प्रेच्छमेतत्पुरस्तात् वल्मीकाग्रात् प्रभवति धनुः खण्डमाखण्डलस्य येन श्यामं वपुततिराम् येन श्यामं वपुरतितरां कान्तिमापाच्यते ते वर्हिणेव स्फुरितरुचिना गोपवेशस्य विश्वो त्वय्यायातं कृषिफलमिति भ्रूविलासानभिज्ञै प्रीतिस्निग्धैर्जनपदवधू लोचनै पीयमानः सद्य शिरोत्कषणशुरभिः क्षेत्रमारुह्यमानम् किञ्चित् पश्चात् व्रजलघुगतिर्भूय एवोत्तरेण त्वामासार प्रशमिति वनो पप्लवं साधुमूर्ध्ना वक्षत्यद्रिध्वश्रमपरिगतं सानुमानाम्रकूटः न क्षुद्रोऽपि प्रथमसुकृता न क्षुद्रोऽपि प्रथमसुकृता पेच्छया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चै छन्नोपान्तः परिणतफल द्योतिभिकाननाम्रै त्वय्यारूढे शिखरमचलः स्निग्धवेणीशवर्णे नूनं यास्यत्यमरमिथुन प्रेक्षणीयामवस्थां मध्ये श्यामस्तन इव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधू भोक्तकुञ्जं मुहूर्तं तोयोत्सर्गद्रुततरगतिस्तत्परं वात्मतीर्णः रेवां द्रक्षशुपलविषुमे विन्ध्यपादे विशीर्णा भक्तिच्छेदैरिव विरजितां भूतिमङ्गे गजस्य
तस्यस्तिक्तैर्वनगजमदैर्वाशितं वान्तवृष्टिर्जम्बुकुञ्जप्रतिहरतरवं तोयमादाय गच्छे अन्तःसारं घनतुलयूयं नानिलः सच्यते त्वां रिक्तः सर्वो भवति हि लघुः रिक्तः सर्वो भवति हि लघुः पूर्णता गौरवाय निपदृष्ट्वा हरितकपिशं केसरैरर्धरूढैः आविर्भूत प्रथममुकुला कन्दलीश्चानुकचं जग्ध्वारण्येष्वधिकशुरभिं गन्धमाघ्राय चोर्व्या शारङ्गास्ते जललवमुचः सूचयिष्यन्ति मार्गम् अम्भोबिन्दुग्रहणचतुरांश्चातकान् वीक्षमाणा श्रेणीभूता परिगणनया निर्दिशन्तो बलाका त्वामाशाद्यस्तनितशमये मानयिष्यन्ति शेधा शोत्कम्पान् प्रियसहचरी सम्भ्रमालिङ्गितानि उत्पश्यामि द्रुतमपि सखे मत्प्रियार्थ इयाशो कालक्षेपं ककुवशुर्भो पर्वते पर्वते ते शुक्लाभाङ्गैः सजलनयनैः स्वागतीकृत्य केका शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केका प्रत्युद्यात कथमपि भवान् गन्तुमासु व्यवश्येत् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः निडारम्भैर्गृहबलिभुजाम् आकुलग्रामचैत्या त्वय्यासन्ने परिणतफल श्यामजम्बूवनान्ता सम्पत्स्यन्ते कतिपयदिनस्थायि हंसा दशार्णा सम्पत्स्यन्ते कतिपयदिनस्थायि हंसा दशार्णा तेषां दिक्षु प्रतिद्विदिशा लक्षणां राजधानीं गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्धा तिरोपान्तस्तनितशुभगं पाश्यसि स्वादुयस्मान् शभ्रुभृङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मि निचैराख्यं गिरिमधिवसेस्तत्र विश्रामहेतोः तत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैकदम्बैः यप्रणयस्त्रीरतिपरिमलोद्गारभिर्नागरा
विद्यमानी प्रथयति शिला वेश्मभिरवनानि विश्रांत संव्रजवन नदी तीरजातानि सिंचन उद्यानानां नवजलकणैर्यूथिका जालकानि गण्डस्वेदापनयन रुजा क्लान्तकर्णोत्पलानां छायादानाक्षणपरिचितः पुष्पलावीमुखानां वक्रपन्था यदपि भवतः प्रस्थितस्योत्तराशां शोधोषङ्गप्रणयविमुखो माश्मभूरुज्जयिन्या विद्युद्यामस्फुरितचकितैस्तत्र पौराङ्गनानां लोलापाङ्गैर्यदि न रमसे लोलापाङ्गैर्यदि न रमसे लोचनैर्वञ्चितोषि विचिक्षोभस्तनितविहग श्रेणिकाञ्ची गुणाया संसर्पन्त्यास्खलितशुभगं दर्शितावर्तनाभे निर्विन्द्याया पथिभवरशाभ्यन्तरशन्निपत्य स्त्रीणामाद्यं प्रणयवचनं विभ्रमो हि प्रियेषु वेणीभूतप्रतनुषलीला तामतीतस्य सिन्धुः पाण्डुच्छाया तटरुहतरु भ्रंशभिर्जीर्णपर्णै सौभाग्यं ते सुभग्रविरहा वस्थया व्यञ्जयन्ति कार्चम्येन त्यजति विधिना सत्त्वयैवोपपाद्यः प्राप्यावन्तीं उदयनकथा कोविदग्रामवृद्धा पूर्वोदिष्टामुपसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां गतानां स्वल्पीभूते सुचरितफले स्वर्गिणां गतानां शेषे पुण्यैर्हृतमिव दिवः कान्तिमत्खण्डमेकं दीर्घीकुर्वन् पटुमदकलं कूजितं सारुषाणां दीर्घीकुर्वन् पटुमदकलं कूजितं सारुषाणां प्रत्युषेषु स्फुटितकमला मोदमैत्री कषायः यत्र स्त्रीणां हरति शुरत ग्लानिमङ्गानुकूलः सिप्रभातः प्रियतम इव प्रार्थना चाटुकारः हारस्तारांस्तरलगुटिकान् कोटिशः शङ्खसूक्तिः
सस्पश्यामान्मरकतमणिन् उन्मयूखप्ररोहान् दृष्ट्वा यस्यां विपणरचिता विन्द्रुमाणां च भङ्गान् संलक्ष्यन्ते सलिलनिधयस्तोयमात्रावशेषः प्रद्योतस्य प्रियदुहितरं वत्सराजोत्रजन्मे हेमं तालद्रुमवनमभूदत्र तस्यैव राज्ञः अत्रोद्भ्रान्तः किल नरगिरिः स्तम्भमुत्पाट्य दर्पा दित्यगन्तुं रमयति जनो यत्र बन्धूनभिज्ञः पत्रश्यामादिनकरहयस्पर्धिनो यत्र वाहा शैलोदग्रास्त्वमिव करिणो वृष्टिमन्तप्रभेदान् योधाग्रण्यः प्रतिदशमुखं संयुगेतस्तिवांसः प्रत्यादिष्टाभरणरुचयश्चन्द्रहासव्रणाङ्कैः जालोद्गीर्णैरुपचितवपुः केशसंस्कारधूपैर्बन्धुप्रीत्या भवनशिखिभिर्दत्तनृत्योपहारः हर्म्यश्वस्था कुसुमसुरभिरध्वखेदं नयेथा हर्म्यश्वस्था कुसुमसुरभिरध्वखेदं नयेथा लक्ष्मीं पश्यन् ललितवनिता पादरागाङ्कितेषु। धन्यवाद।